नमस्ते समृद्धि वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। केरलराज्ये पीएम-श्री सम्बन्धिनि शिक्षाविषये आसन्न मुखामुख भाषणं विफलम् अजायत। मुख्यमंत्री श्री पिणराई विजयन महोदयस्य CPI मुख्यकार्यदर्शि श्री बिनोय് विश्वस्य च सोमवारे आलपुഴ अतिथि मन्दिरे उद्देशं होरापरिमितकाले कृतभाषणे समवाय निर्देशः न अजायत। अस्मिन् भूमिकायां बुधवासरे समापन्न मन्त्रिमण्डल अधिनिवेशे CPI मन्त्रिणः न भागभाजः भविष्यन्ति इति कथ्यन्ते। तद्देशन निर्वाचन दिवसः समापन्ने सति अस्मिन् विषये इतरघटककक्षिणः अपि आशङ्कायामेव वर्तन्ते। बभ्रम्यमाणशुनकानां विषये केरलराज्यम् अभिव्याप्य त्रयाणां राज्यानां मुख्यकार्यदर्शिनः नवंबर मासस्य तृतीये दिने साक्षात् आगन्तुं सर्वोच्चन्यायालयेन निर्णयं कृतम् अस्ति। बभ्रम्यमाण विषये सर्वोच्चन्यायालयेन समर्पित ABC निर्देशानां पुरोगतयः सत्यवाङ्मूलेन असमर्पितविषये एव सर्वोच्चन्यायालयस्य निर्णयः। यदि मुख्यकार्यदर्शिनः न सन्निहिताः सन्ति तर्हि वर्धितमूल्यदण्डम् अनुशासनक्रममपि समभवेयुः इति सूचनां च सर्वोच्चन्यायालयः सूचनाम् अदात्। अस्मिन् विषये शाश्वतदेशीयनयं रूपीकरणीयम् इति अतीत आगस्ट् मासस्य 22 दिने सर्वोच्चन्यायालयः व्यक्ततां कृतवान् आसीत्। धन्यवादः।